ॐ गं गुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ सं सरस्वत्यै नमः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नादाय सीताय पदये नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहग्रहीताङ्गं माम् उद्धर भवार्णवात्। एकाशीतितमः सर्ग माया सीता विज्ञाय तु मनस्तस्य राघवस्य महात्मनः संनिवृत्त्याहवा तस्मात् संविशेषपुरं तदाम् सोऽनुस्मृत्य तेषां राक्षसानां तरस्विनां क्रोधताम्रेक्षणशूरो निर्जगामामहाद्युति स पश्चिमेन द्वारेण निर्ययौ राक्षसैर्वृदा इन्द्रजित्तु महावीर्या पौलस्त्यो देवकण्ठकाम् इन्द्रजित्तु ततो दृष्ट्वा भ्रातरौ रामलक्ष्मणौ रणायाबुध्यतौ वीरौ मायां प्रादुष्करोत्तदा इन्द्रजित्तु रथेश्चाप्य सीतां मायामयीं तदा बलेन महदावृत्य तस्य पदमरोचयत् मोहनार्थं तु सर्वेषां बुद्धिं कृत्वा सुदुर्मदी हन्तुं सीतां व्यवसितो वानराभिमुखो ययौ तं दृष्ट्वा त्वभिन्निर्यान्तम् अगर्याकाननौकसा उत्पेदुरभिसं क्रुद्धा शीलाहस्तायुत्सवाम् हनुमान् पुरदस्तेषां जगाम कविकुञ्जरा प्रगृह्य समुहसृगं शृङ्गं पर्वतस्य दुरासदं स ददर्शहदानन्दं सीतामिन्द्राजितो रथे एकवेणीरदां दीनामुपवासकृशाननं परिक्लिष्टैकवसनामवृजां राघवप्रियां रजोमलाभ्यामालिप्ते सर्वात्रै वरस्त्रियं सर्वगात्रै वरस्त्रियं तां निरीक्ष्य मुहूर्तं तु मैथिलीत्यद्य वस्यतु बभूवाजिरदृष्टा हि तेन सा जनकात्मजां तां दीनां मलदिग्धाङ्गीं रतस्तां दृश्यमैथिलीं बाष्पपर्यङ्कुलमुखो हनुमान् व्यथितोऽभवत् अब्रवीत्तां तु शोकात्तां निरानन्दां तपस्विनीं सीतां रथस्थितां दृष्ट्वा राक्षसेन्द्रसुधाश्रितं किं समर्थितमस्येति चिन्तयन् स महाकपि सः नैर्तैर्वानरश्रेष्ठैरभ्यधावत रावणीम् तद्वानरबलं दृष्ट्वा रावणि क्रोधमूर्च्छिता कृत्वा विकोशं नस्त्रिंशं मूर्धनि सीताम्बरामृशत् तां स्त्रियं पश्यतां तेषां ताडयामास रावणी रोषन्तीं राम रामेति मायया योजितां रथे गृहीतमूर्धजां दृष्ट्वा हनुमान् दैन्यमागत शोकजं वारिनेत्राभ्य असृजन्मारुतात्मजां तां दृष्ट्वा चारु सर्वाङ्गीं रामस्य महिषीं प्रियम् अब्रवीत् परुषं वाक्यं क्रोधाद्रक्षोदिपात्मजम् दुरात्मन्नात्मनाशाय केशवक्षे परामृश ब्रह्मर्षीणां कुले जातो राक्षसीं योनिमाश्रिता दिक्त्वां पापसमाचारं यस्य ते मदिरीदृशी नृशंसानार्य दुर्वृत्ता क्षुद्रपापपराक्रमम् अनार्यस्येदृशं कर्म कृणादे नास्ति निर्घृणा च्युता ग्रहाश्च राज्याश्च रामहस्ता च मैथिली किं तवेषा परार्धा हि यदेनं हन्तुमिच्छसि सीतां च हत्वा न चिरं जीविष्यसि कथं जनां वदार्हकर्म कर्मणानेन मम हस्तगतो ह्यसि ये च स्त्रीख्यादिनां लोकवद्यैश्च कुत्सिताम् इह जीवितमुत्सृज्य
प्रेत्य तान् प्रतिपल्स्यसे इति ब्रुवाणो हनुमान् सायुधैर्हरिभिर्वृता अभ्यतावत संक्रुद्धो राक्षसेन्द्रसुतं पदी आपदन्तं महावीर्यं तदनीकं वनौकसं यक्षसं भीमवेगानाम् अनीकं दुन्यवास्यता सतां बाणः सहस्रेण विक्षोभ्य हरिवाहिनीं हरिश्रेष्ठं हनूमन्दमिन्द्रजित् प्रत्युपाजः सुग्रीवस्त्वं च रामश्च यन्निमित्तमिहागता तां हनिष्यामि वैदेहीमद्यैव तपश्यता इमां हत्वा ततो रामलक्ष्मणं त्वां च वानरम् सुग्रीवं च वदिष्यामि तं चानार्यं विभीषणं न हन्तव्या श्रियश्चेदि यद्ब्रवीषि प्लवङ्गमं पीडाकार अमित्राणां यत् स्यात् कर्तव्यमेव तत् तमेव मुक्त्वा रुदतीं सीतां मायामयीं तदाम् शितधारेण गद्धेन निजखानेन्द्रजित् स्वयं यज्ञोपवीतमाहूय भिन्नादेन तपस्विनी सा पृथिव्या मृदुश्रोणीपपाद प्रियदर्शना तामिन्द्रजित् स्वयं हत्वा हनुमन्तमुवाजः मया रामस्य पश्येमं कोपेन च निषूदिताम् एषा विशस्ता वैदेही विफलो वा परिश्रमम् ततः खड्गेन महता हत्वा तामिन्द्रजित् स्वयं हृष्टसशमसमास् रथमास्ताय विननादमहास्वनं शुश्रुवो शब्दमधूरे प्रत्यवस्थितं व्यादिदास्यस्य न तदस्तद्दुर्गं संसिदस्य च तदा तु सीतां विनिहत्य दुर्मदि प्रकृष्ट चेदा स बभूव रावणीतं हृष्टरूपं समुदीक्ष्य वानरा विषण्णरूपा सहसा प्रदुद्रुवो इत्यर्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे माया सीतावधो नाम एकाशीतितमः सर्गः